ह्रीङ्कारासनगर्भितानलशिखां सौः क्लीं कलां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधाधौतात्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां स्रग्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसंसारिणीम्। अस्य श्रीशुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रियाधिष्ठायी वरुणादित्यऋषयः देवी गायत्रीछन्दः सात्विकककारभट्टारकपीठस्थित कामेश्वराङ्कनिलया महाकामेश्वरी श्रीललिता पराभट्टारिका देवता। ऐं बीजं क्लीं शक्तिः सौः कीलकं मम खड्गसिद्ध्यर्थे सर्वाभीष्टसिद्ध्यर्थे जिपे विनियोगः। आरक्ताभां त्रिनेत्राम् अरुणिमवसनां रत्नताटङ्करम्याम् अस्ताम्बोजैश्च पाशाङ्कुश मदनधनुस्सायकैर्विस्फुरन्तीम् आपीनोत्तुङ्गवक्षोरुह कलशलुटत्तारहारोज्ज्वलाङ्गीं ध्यायेदम्बोरुहस्ताम् अरुणिमवसनाम् ईश्वरीम् ईश्वराणाम्